शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्. భగవద్గీత ఇప్పుడు 224th క్లాస్ ఈరోజు 223rd 2024th అనుకున్నా 223rd క్లాస్ ఈరోజు. మనము టీటీడీ కాంపిటీషన్ కోసము 30 శ్లోకాస్ అయిపోయినాయి. 31st 43 సో 7 ఈరోజు 7 రేపు చెప్పుకుందాము. అట్లా చేద్దాం. స్టార్టింగ్ విత్ కార్తీక్ చెప్పప్ప. yes sir. ఏ మే మతమిదం నిత్యం ये मे मतमिदं नित्यं ये मे मतमिदं नित्यं ये मे मतमिदं नित्यं అనుతిష్ఠంతి మానవాః अनुतिष्ठन्ति मानवाः अनुतिष्ठन्ति मानवाः अनुतिष्ठन्ति मानवाः ఏ మే మతమిదం నిత్యం అనుతిష్ఠంతి మానవాః ये मे मतमिदं नित्यं अनुतिष्ठन्ति मानवाः ये मे मतमिदं नित्यं अनुतिष्ठन्ति मानवाः ये मे मतमिदं नित्यं अनुतिष्ठन्ति मानवाः శ్రద్ధావంతో న సూయంతః श्रद्धावन्तो न सूयन्तः श्रद्धावन्तो न सूयन्तः श्रद्धावन्तो न सूयन्तः ముచ్యంతే తేపి కర్మభిః मुच्यन्ते तेऽपि कर्मभिः मुच्यन्ते तेऽपि कर्मभिः मुच्यन्ते तेऽपि कर्मभिः శ్రద్ధావంతో న సూయంతః ముచ్యంతే తేపి కర్మభిః श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः ఏ మే మతమిదం నిత్యం అనుతిష్ఠంతి మానవాః శ్రద్ధావంతో న సూయంతః ముచ్యంతే తేపి కర్మభిః ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः వెరీ గుడ్ అబ్బా. అనిరుద్ధ చెప్పమ్మా. ये मे मतमिदं नित्यं अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः ఇంకొకసారి కూడా చెప్పి 2 సార్లు చెప్పి ఇంకొకసారి చెప్పి ఏ మే మతమిదం ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः వెరీ గుడ్. వర్షిని వాళ్ళతో మళ్ళీ చెప్తారమ్మా. వాళ్ళ మదర్ అక్కడే ఉన్నారేమో. ఎందుకంటే మళ్ళీ పిల్లలకి అందరికి మిగతా వాళ్ళందరికి చెప్తారు కదా, అప్పుడు వాళ్ళకి చెప్పిస్తాను. వీళ్ళ కాంపిటీషన్ పోయేవాళ్ళు కాబట్టి వీళ్ళకు చెప్పించేస్తాను దీన్ని. అభినవ్ మళ్ళీ నెక్స్ట్ శ్లోకం చెప్పప్ప. ఏ త్వే తదభ్యసూయంతః
ये त्वेतदभ्यसूयन्तः ये त्वेतदभ्यसूयन्तः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् नानुतिष्ठन्ति मे मतम् नानुतिष्ठन्ति मे मतम् नानुतिष्ठन्ति मे मतम् ये त्वेतदभ्यसूयन्तः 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 नानुतिष्ठन्ति ते मतम् नानुतिष्ठन्ति मे मतम् ते కదా नानुतिष्ठन्ति मे मतम् है ना सर्व नानुतिष्ठ అవునులే सर्वज्ञान विमूढांस्तान् सर्वज्ञानविमूढांस्तान् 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 विद्धि नष्टान चेतसः विद्धि नष्टान चेतसः विद्धि नष्टान चेतसः विद्धि नष्टान चेतसः सर्वज्ञान विमूढांस्तान् विद्धि नष्टान चेतसः सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति ते मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः నువ్వు చెప్పప్పా एतद् एत्वेतभ्य एतेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञान् विमूढांस्तान् विद्धि नष्टान चेतसः एत्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः Yes, sir. ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः. Yes, sir. ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः. सदृशं चेष्टते स्वस्याः सदृशं चेष्टते स्वस्याः सदृशं चेष्टते स्वस्याः सदृशं चेष्टते स्वस्याः प्रकृते ज्ञानवानपि प्रकृतेर्ज्ञानवानपि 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 ప్రకృతే జ్ఞాన కాదు ప్రకృతే జ్ఞానవానపి प्रकृतेः ज्ञानवानपि प्रकृते ज्ञानवानपि प्रकृते ज्ञानवानपि सदृशं चेष्टते स्वस्याः प्रकृते ज्ञानवानपि
सदृशं चेष्टते स्वस्याः प्रकृतेः ज्ञानवानपि सदृशं चेष्टते स्वस्याः प्रकृतेः ज्ञानवानपि सदृशं चेष्टते स्वस्याः प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि प्रकृतिं यान्ति भूतानि प्रकृतिं यान्ति भूतानि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति निग्रहः किं करिष्यति निग्रहः किं करिष्यति निग्रहः किं करिष्यति प्रकृतिं यान्ति भूतानि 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 निग्रहः किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेः ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेः ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेः ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेः ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति स भूतानि निग्रहः किं करिष्यति వీళ్ళకి బోర్ కొట్టానమ్మా వీళ్ళిద్దరికి వర్షిణి వాళ్ళకి బోర్ కొట్టొచ్చునేమో కదా తెలియదే పాపం వీళ్ళిద్దరు పిల్లలు వచ్చారా మీకు మళ్ళీ చెప్పిస్తాను మీ వర్షిణి సరేనా నెక్స్ట్ క్లాస్ పిల్లలకి అంతా వస్తారు కదా మిగతా మిగతా వాళ్ళ జతలో చెప్పిస్తా మీకు సరేనా ఇవన్నీ మళ్ళీ చెప్పిస్తా మీకు సరే మళ్ళీ నెక్స్ట్ వచ్చేసి అనిరుద్ధ చెప్పప్ప ఇంద్రియస్యేంద్రియస్యార్థే इन्द्रियस्येन्द्रियस्यार्थे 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 रागद्वेषौ व्यवस्थितौ रागद्वेषौ व्यवस्थितौ रागद्वेषौ व्यवस्थितौ रागद्वेषौ व्यवस्थितौ इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तयोर्नवशमागच्छेत् तयोर्नवशमागच्छेत् तयोर्नवशमागच्छेत्
तौ ह्यस्य परिपन्थिनौ औह्यस्य परिपन्थिनौ औह्यस्य परिपन्थिनौ औ కాదు తౌ औह्यस् తౌ హ్యస్య తౌ తాకు తా ఉంది కదా టట డగన టట డగన తౌ తౌ హ్యస్య పరిపంథినౌ तौह्यस्य परिपन्थिनौ तौह्यस्य परिपन्थिनौ तौह्यस्य परिपन्थिनौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ तयोर्नवशमागच्छेत् तौह्यस्य परिपन्थिनौ तयोर्नविषमागच्छेत् वशमागच्छेत् तौह्यस्य वशमागच्छेत् तयोर्नवशमागच्छेत् तौह्यस्य परपन्थिनौ तयोर्नवशमागच्छेत् तौह्यस्य परिपन्थिनौ तयोर्नवशमागच्छेत् तौह्यस्य परिपन्थिनौ इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौह्यस्य परपन्थिनौ इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ वशम् वशमागच्छेत् तौह्यस्य परिपन्थिनौ इन्द्रियस्यार्थे रागद्वेषौ रागद्वे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौह्यस्य परपन्थिनौ పర అంటున్నావు పరి పరి అభినవ్ చెప్పప్ప 2 సార్లు చెప్పు इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौह्यस्य परिपन्थिनौ इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौह्यस्य परिपन्थिनौ కార్తీక్ Yes, చెప్పు sir. Yes, sir. इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः श्रेयान् स्वधर्मो विगुणः श्रेयान् स्वधर्मो विगुणः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् परधर्मात् स्वनुष्ठितात् परधर्मात् स्वनुष्ठितात् परधर्मात् स्वनुष्ठितात् श्रेयान् स्वधर्मो विगुणः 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 परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः स्वधर्मे निधनं श्रेयः स्वधर्मे निधनं श्रेयः स्वधर्मे निधनं श्रेयः
परधर्मो भयावहः परधर्मो भयावहः परधर्मो भयावहः परधर्मो भयावहः स्वधर्मे निधनं श्रेयः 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 परधर्मो भयावहः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठिता स्वधर्मे निधनं श्रेयः परधर्मो भयावहः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठिता स्वधर्मे निधनं श्रेयः परधर्मो भयावहः श्रेयः स्वधर्मो विगुणः परधर्म स्वनुष्ठिता स्वधर्मे निधनं श्रेयः परधर्मो भयावहः వెరీ గుడ్ అభినవ్ చెప్పప్ప श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् ఈ రోజు నేనేం చేశానంటే 7:48 వరకు పెట్టకుండా 7:45 పెట్టిన పొరపాటున అది ఎండ్ అయిపోతుంది ఇంకా 2 minutes ఉంది కాబట్టి 35 శ్లోకాలు 5 శ్లోకాలు మాత్రమేనా ఈరోజు రేపు చెప్పుకుందామా అయితే ఇవాళ కాయన వాసి చెప్పింటాను తర్వాత టైం ఉంటే చెప్పుకుంటుందాం సరేనా చేస్తాం కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యద్యత్ సకలం పరస్మై నారాయణాయేతి సమర్పయామి సర్వం శ్రీకృష్ణార్పణమస్తు